मुत्तुमारी महादेवी मणिमाला विभूषितां त्रिनेत्रां वरदां देवीं अम्बिकां तां नमाम्यहं। शूलहस्तां दयामूर्तिम् अभयप्रददायिनीं भक्तानामिष्टदात्रीं च मुत्तुमारीं नमाम्यहम्। मुत्तुमारी महादेवी मणिमाला विभूषितां त्रिनेत्रां वरदां देवीं अम्बिकां तां नमाम्यहं। शूलहस्तां दयामूर्तिम् अभयप्रददायिनीं भक्तानामिष्टदात्रीं च मुत्तुमारीं नमाम्यहम्। मुत्तुमारी महादेवी मणिमाला विभूषितां त्रिनेत्रां वरदां देवीं अम्बिकां तां नमाम्यहं। शूलहस्तां दयामूर्तिम् अभयप्रददायिनीं भक्तानामिष्टदात्रीं च मुत्तुमारीं नमाम्यहम्।